अष्टमः पाठः बाबा साहेब अम्बेडकर। स्थिरा भवति विद्या तु नक्षत्राणि यथात्रके खद्योतकल्पा भवति धनजाभा चलाचला। भीमाम्बेडकर शतकम्। यथा आकाशे नक्षत्राणि तथा विद्या अपि अत्र स्थिरा भवति। धनजाभा तु खद्योतकल्पा इव चलाचला भवति। चर्चां कुर्वन्तु। अम्बेडकर बाल्यादेव वाचने मग्नः आसीत्। पिता तस्य वाचनशीलं प्रोत्साहयितुम् ऐच्छत्। तदर्थं पुस्तकानि क्रेतुं धनम् अददात्। अस्य बालस्य धिषणाशक्तिं विज्ञाय बरोडा महाराजः उन्नतविद्याभ्यासाय तं विदेशराज्यं प्रेषितवान्। अध्ययनवेलायामपि 2000 पुस्तकानि क्रीत्वा अम्बेडकर महाशयः पठितवान् इति विस्मयावहः भवति। कालान्तरे अयं धनतत्त्वशास्त्रादिषु विविधविषयेषु गवेषणबिरुदं प्राप्तवान्। विद्याभ्यासानन्तरं भारतं प्रत्यागतोऽयं समाजोद्धारणप्रवर्तनेष्वपि निरतोऽभवत्। स एव मनीषी पश्चात् भारतराज्याङ्गस्य शिल्पी च अभवत्। आधुनिकभारतशिल्पिषु प्रथमगणनीयस्यास्य पूर्णनाम डॉक्टर भीमरावु रामजी अम्बेडकर इति भवति। भारतस्य प्रथमः नियमनीतिन्यायसचिवश्च भवति अयं मनीषी। 90-900तमे वर्षे भारतरत्नपुरस्कारेण सम्मानितोऽयं सर्वदा स्मर्यते।